जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं
शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं तुभ्यं नमामि तुभ्यं नमामि नारायणाय तुभ्यं नमामि जगदीश्वराय हे शान्ताकारं तुभ्यं नमामि हे लक्ष्मीकान्तं